संस्कृत बोधकथा गर्विष्ठः मयूरः। नमस्कारः। अद्य अहम् एकां बोधकथां कथयामि। अस्याः कथायाः नाम गर्विष्ठः मयूरः। पूर्वम् एकस्मिन् वने एकः मयूरः वसति स्म। तस्य पिच्छानि अतीव सुन्दराणि आसन्। वर्षाकाले सः आनन्देन नृत्यं करोति स्म। सर्वे पशवः तं पश्यन्ति स्म। शनैः शनैः मयूरः गर्वितः अभवत्। सः प्रतिदिनं स्वपिच्छानि पश्यति स्म। सः अवदत्, अहं सर्वेषु सुन्दरतमः अस्मि। एकदा एकः सारसः तस्य समीपे उपविष्टः आसीत्। सारसस्य पिच्छानि श्वेतवर्णानि आसन्। तानि मयूरस्य पिच्छवत् न आसन्। मयूरः सारसम् अवदत्, हे सारस, पश्य, मम पिच्छानि कियन्ति सुन्दराणि सन्ति। तव पिच्छानि मम पिच्छवत् सुन्दराणि न सन्ति। त्वं मम इव सुन्दरः न असि। सारसः शान्तः आसीत्। सारसः स्मितेन अवदत्, मित्र, तव पिच्छानि सुन्दराणि सन्ति, किन्तु केवलं रूपं न पर्याप्तं, गुणाः अपि आवश्यकाः। मयूरः तस्य वचनं न अशृणोत्। ततः सारसः आकाशे विहारं कृतवान्। सः बहु दूरं गतवान्। मयूरः अपि आकाशे विहारयितुम् इच्छति स्म, किन्तु सः बहु दूरं गन्तुं न शक्तवान्। तदा सारसः अवदत्, मित्र, रूपं सुन्दरं भवेत्, किन्तु गुणाः अधिकाः महत्त्वपूर्णाः सन्ति। विनयः अपि आवश्यकः। एतत् श्रुत्वा मयूरः स्वदोषम् अजानात्। सः विनयेन अवदत्, मित्र, त्वं सत्यम् अवदः। अद्य प्रभृति अहं गर्वं न करिष्यामि। उभौ मित्रौ आनन्देन वनं प्रत्यागच्छताम्। बोधः। प्रथमः, गर्वः पतनस्य कारणम्। द्वितीयः, रूपात् गुणाः श्रेष्ठाः।